अस्तु उच्यतां हरिकृष्ण महोदय। नमांसि। आं श्रूयते। श्रूयते वदतु भो वदतु भो। सर्वेभ्यः नमस्कारः। मम नाम हरिकृष्णः इति। अत्र ई-भारती सम्पत् नाम एकः ई-ग्रन्थालयः अस्ति। तस्य ग्रन्थालयस्य विषये किञ्चित् निमेषद्वयपर्यन्तम् अहं वक्तुम् इच्छामि। ई-भारती सम्पत् इति कश्चन ई-ग्रन्थालयः। सः ग्रन्थालयः संस्कृतविश्वविद्यालयानां तथा विदुषां च सहकारेण संस्कृतभारत्या संस्कृतसंवर्धनप्रतिष्ठानेन च विन्यस्तः अस्ति। अत्र ग्रन्थानां प्राप्तिः इत्येव अस्माकं लक्ष्यमस्ति। तथैव सर्वे ग्रन्थाः बहवः ग्रन्थाः संस्कृतस्य भिन्नभिन्नजालपुटेषु भिन्नभिन्नप्रकारेषु लभ्यन्ते, परन्तु तत्र कुत्रापि सर्च फेसिलिटी नास्ति। अन्वेषणं कर्तुं न शक्यते। पुस्तकेषु वा नो चेत् तस्मिन् वेब्सैट् मध्येषु वा वेब्सैट् मध्ये वा बहुत्र सर्च कर्तुं न शक्यते इत्यतः सर्वेषां तादृशानां संस्कृतग्रन्थानाम् आनयनं संग्रहं कृत्वा एकत्र एव वयं तस्य रिप्रेसेण्टेशन् कुर्मः। अत्र आगत्य छात्राः वा शिक्षकाः वा संस्कृतप्रेमिणः वा पुस्तकान् पठितुं शक्नुवन्ति। विशिष्य डेवलपमेंट ऑफ सर्चेबल कॉर्पस तदेव अस्माकं मुख्यं लक्ष्यमस्ति। सर्वेषु संस्कृतग्रन्थेषु अन्वेषणयोग्यतायाः सम्पादनमेव अस्माकं तदर्थमेव अस्माकं परिश्रमः, तदेव अस्माकं लक्ष्यमस्ति। अत्र ग्रन्थाः अत्र सर्वे द्रष्टुं शक्नुवन्ति इति भासते। अत्र ई-भारती सम्पतः जालपुटम् उद्घाटितमेव अस्ति। e-bharati-sampat.in इति अस्माकं जालपुटस्य परिसन्धिः। अत्र बुक् कैटेगरीस् इत्यस्मिन् पुस्तकानां संग्रहः भवति। अत्र ई बुक् यूनिकोड इति विभागद्वयम्। ई बुक् इत्युक्ते तत् केवलं पुस्तकानां पठनं तत्र शक्यम्। अत्र पश्यामः कर्मप्रदीपः इति पुस्तकमस्ति। तत्र तस्य विषये सर्वविवरणं वर्तते। तथैव पुस्तकस्य पठनमपि कर्तुं शक्यते। अत्र अन्वेषणं वा तादृशं वा किमपि कार्यं न शक्यते। केवलम् एकं PDF और ई बुक् रीडर् इति एतस्य स्वरूपम्। तथैव यदि पश्यामः द्वितीयः विभागः अस्ति यूनिकोड विभागः। अत्र अस्माभिः समानपुस्तकानि एव प्राप्तुं शक्यन्ते। तथैव तेषु पुस्तकेषु अन्वेषणं कर्तुं शक्यते। पुस्तकेषु तथैव सम्पूर्ण अस्माकं यूनिकोड सङ्ग्रहे अपि सर्च अथवा अन्वेषणं कर्तुं शक्यते। तदेकवारं पश्यामः। प्रूफ्रेड् नान् प्रूफ्रेड् इति विभागद्वयमस्ति। केचन ग्रन्थाः संशोधिताः सन्ति, केषाञ्चन ग्रन्थानां संशोधनं सर्वेषां ग्रन्थानां संशोधनं चलति एव। अत्र संशोधितग्रन्थानां विभागः मया उद्घाटितः। अत्र भगवद्गीता शाङ्करभाष्यमिति एषः संशोधितः ग्रन्थः अस्ति। अत्र पश्यामः रीड् चैप्टर्स्। एषः ग्रन्थः महान् इत्यतः अध्यायशः विभज्य अत्र स्थापितः वर्तते। अत्र अध्यायानां नामानि दृश्यन्ते। यस्मिन् अध्याये अस्माभिः गन्तव्यं तत्र गन्तुम् अत्र केवलं नोदनं करणीयं नाम्नः उपरि। तथैव अस्मिन् सम्पूर्णे पुस्तके अस्माभिः सर्च कर्तुमपि शक्यते। अधुना एकं पदम् अत्र सर्च कृत्वा पश्यामः। कर्म इति एकं पदं सर्च कृत्वा पश्यामश्चेत् एतावद्वारम् अस्मिन् पुस्तके कर्म इति पदम् आगतमस्ति। पुनः यत्र गन्तव्यम् इत्युक्ते अधुना प्रथमः अंशः अत्र आगतः अस्ति, द्वितीयः एवं क्लिक् करणेन सर्वत्र एतस्मिन् पुस्तके यावद्वारं तत् पदमागतं सर्वत्र दर्शयति। तत् अस्माभिः पठितुं शक्यते। एवं सर्वेषां संस्कृतग्रन्थानां सर्चेबल फॉर्मेट् निर्माणमेव अस्माकं लक्ष्यमस्ति। तथैव अस्माकं होम् पेज् मध्ये एव एकं सर्च बॉक्स दत्तमस्ति। अत्र पुस्तकनाम्नः अनुगुणं वा नो चेत् बै ऑथर पब्लिशर् यत्किमपि दत्वा अस्माभिः अन्वेष्टुं शक्यते। अधुना सिद्धान्तकौमुदी इति अन्विषामः, बुक् नेम् इति दत्वा, तदानीम् अस्मिन् सङ्ग्रहे सिद्धान्तकौमुदी ग्रन्थाः अत्र दृश्यन्ते। एतस्यापि पठनम् अस्माभिः शक्यते। एतेषु अपि यूनिकोड तथा ई बुक् इति उभयोः पठनं शक्यते। तथैव एतेषाम् आरोपितानां ग्रन्थानां वस्तुतः सर्वेषां पुस्तकानां OCR इति एकं तन्त्र एतदस्ति। तेन द्वारा पुस्तकानां यूनिकोड सम्पादनं क्रियते। तदनन्तरमेव अत्र आरोपणम्। अतः मेशिन् ट्रान्स्लेटेड् भवति इत्यतः
अत्र दोषाः तु सन्ति एव, तेषां दोषाणां निवारणम् अपि अस्माभिः करणीयमस्ति। शुद्धपुस्तकानि अस्माभिः देयानि प्राप्तव्यानि च। अतः तदर्थम् एडिटिङ्ग् इति सम्पादनार्थमपि व्यवस्था कल्पिता अस्ति। एवं यः कोऽपि जनः अत्र एडिटर् रूपेण पञ्जीकरणं कर्तुं शक्नोति। तदर्थम् अत्र जालपुटस्य दक्षिणभागे तदर्थं व्यवस्था कृता अस्ति। क्रिएट् एन् अकौण्ट् इत्यत्र गत्वा एडिटिङ्ग् रजिस्टर् कर्तुं शक्यते। तदनन्तरं पुस्तकानां प्राप्तिः ततः एव शक्यते। अस्मिन् सङ्ग्रहे के पुस्तकाः सम्पादयितुं शक्याः तेषां सर्वेषां पुस्तकानाम् आवलिः अत्र विद्यते। शास्त्रानुगुणम् अत्र विभक्तमस्ति। अत्र वेदाङ्गं व्याकरणम् इति गच्छामश्चेत् तत्र ये ग्रन्थाः सम्पादनार्थं स्थापिताः तेषां सर्वेषां ग्रन्थानाम् आवली आगच्छति। इतः रिक्वेस्ट् वयं प्रेषयितुं शक्नुमः। व्यू बुक् इत्यत्र गत्वा पुस्तकं द्रष्टुं शक्यते। तदनन्तरम् अस्माभिः यदि अहम् इच्छामि एतस्य पुस्तकस्य सम्पादनं मया करणीयमिति तदानीम् अत्र सेण्ड् रिक्वेस्ट् इति कृत्वा रिक्वेस्ट् अपि प्रेषयितुं शक्यते। तदानीं भवतः अकौण्ट् प्रति पुस्तकस्य प्रेषणं भवति। एवम् एकस्मिन् पार्श्वे PDF भवति, अपरस्मिन् पार्श्वे तस्य यन्त्रारोपितं यूनिकोड् भवति। तस्य संशोधनं कर्तुं शक्यते, तस्य समर्पणमपि कर्तुं शक्यते। एवं सर्वेषां ग्रन्थानां सम्पादनं कृत्वा अस्माकम् ईभारती सम्प्रति तस्य आरोपणं करणीयम्। एवं च सर्वेषां संस्कृतग्रन्थानाम् एकमात्रं प्राप्तिस्थानम् अस्माकम् ईभारती सम्पत् भवेदिति अस्माकम् इच्छा अस्ति। तथैव सर्वेषु ग्रन्थेषु अन्वेषणयोग्यतायाः सम्पादनमपि अस्माकं मुख्यं लक्ष्यमस्ति। एतन्निमित्तं सर्वेषां संस्कृतजनानां सहकारः अपेक्षितः अस्ति, विशिष्य तत्र ग्रन्थसम्पादनविषये। अतः भवन्तः सर्वे एकवारम् ईभारती सम्पत् इत्यत्र गत्वा पश्यन्तु। तदनन्तरं ये केऽपि संशोधनं सम्पादनं कर्तुं शक्नुवन्ति कृपया अत्र सम्पादकरूपेण रजिस्टर् कुर्वन्तु इति वयं प्रार्थनां कुर्मः। एवम् ईभारती सम्पदः विषये तावदेव। धन्यवादः। नमस्ते। धन्यवादः हरिकृष्णन्, धन्यवादः। सम्यक् अस्ति, धन्यवादः महोदय। सम्यक् अस्ति। तत्तु सर्वेषाम् इदं कर्तव्यम् अस्ति, न केवलं विदुषां कर्तव्यं, विदुषां तु महान् लाभः अत्र भवति। महान् लाभः भवति लघु प्रयत्नेन। इदानीं तत्र उक्तं पश्यन्तु, कर्म इति शब्दः कतिवारम् आगच्छति शाङ्करभाष्ये, गीताभाष्ये। एतादृशरीत्या वयं तु बहु स्टाटिस्टिक्स् इति उच्यते किल, तत् ज्ञातुं शक्नुमः। तेन बहु अग्रे नयनं भविष्यति संस्कृतभाषायाः। एकम् उदाहरणं वदामि। अस्माकं शाब्दबोधवर्गः एव भवति, तथापि वदामि। तत्र कश्चन विषयः एकेन ग्रन्थकारेण बहुवारम् उक्तः वर्तते। कतिवारम् उक्तः वर्तते इति तु अस्माभिः सर्च् कर्तव्यं चेत् पुस्तकम् इतस्ततः पुनः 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 द्रष्टव्यं। कदाचित् ओवर्सैट् इति उच्यते किल, तेन तु अज्ञातमपि भवति, संख्या तु ज्ञाता न भवति। इदं तु बहु समीचीनं कार्यम् अस्ति। तत्र सर्च् क्रियते चेत् अयं विषयः कतिवारम् आगच्छति इति अस्माभिः ज्ञातुं शक्यते। बहु समीचीनम् अस्ति, परन्तु बहु सुलभीकृतम् अस्ति शास्त्रपठनं। महान् धन्यवादः। सर्वैरपि उपयोक्तव्यम् इति मम पक्षतः अपि प्रार्थना वर्तते। धन्यवादः। तद् सम्पादकत्वं कष्टं किमपि नास्ति। अत्र स्वयमेव एकं पुस्तकं स्वीकृत्य एवं पठामश्चेत्, यदि साधारणः विद्वान् भवति तत्र तत्र त्रुटिः तेन परिष्कृत्य, त्रुटिं परिष्कृत्य सः गन्तुं शक्नोति। अतः सर्वे पुरतः आगच्छन्तु। धन्यवादः। धन्यवादः। मान्याः, अद्य वयं समासविषये किञ्चित् पश्यामः। वैयाकरणानाम् अत्यन्तम् इष्टः अयं विषयः, परन्तु बहु विचारगर्भः वर्तते।
समर्थ पदविधिः इत्यस्ति व्याकरणसूत्रं। पदसम्बन्धी विधिः समर्थाश्रितो बोध्यः इति। अन्यत्रापि समर्थाद् वा प्रथमात् इत्यस्ति। समर्थ शब्दः सूत्रे वर्तते। विधिः नाम विधीयमानः इत्यर्थः। पदसम्बन्धी यो विधिः विधीयमानः इत्यर्थः। समर्थाश्रितः भवति इति। मया वाक्यान्ते उच्यन्ते, अर्थः नोच्यते, अर्थः अनन्तरं वक्ष्यते। अत्र विशेषः कः इति चेत् सापेक्षम् असमर्थवत् भवति इति आह भगवान् भाष्यकारः। सापेक्षत्वं तु नेष्यते इति। इदं सर्वं प्रथमतः मनसि धर्तव्यम्। इतः परं समासशक्तिविषये गन्तव्यम्। तत्र समासशक्तिविषये वयं गच्छामश्चेत् तत्र प्रथमतः इदं द्रष्टव्यम्। एकार्थी भावः व्यपेक्षा इति सामर्थ्यद्वयं वैयाकरणैः उक्तमस्ति। समासे एकार्थी भावः सामर्थ्यं भवति, व्यासे व्यपेक्षा भवति इति। तत्र व्यपेक्षा नाम कः, एकार्थी भावः नाम कः इति प्रश्नः। राजपुरुषः इति समासः, राज्ञः पुरुषः इति वाक्यम्। तत्र राजपुरुषः इति समासे विशिष्टा एका शक्तिः वर्तते। राजपुरुषः इति शब्दः तस्य राजसंबंधी पुरुषः अर्थः इति वयं वदामः। राजसंबंधी पुरुषः अर्थः इति उच्यते किल। राजसंबंधी पुरुषे काचन शक्तिः वर्तते। राजसंबंधी पुरुषे विशिष्टा एका शक्तिः वर्तते। कस्य? राजपुरुष इति समुदायस्य समासस्य अयम् एकार्थी भावः इति उच्यते। व्यपेक्षा नाम तत्र विशिष्टा अपेक्षा व्यपेक्षा पृथक् शक्तिः। राज्ञः पुरुषः इत्यत्र पुरुषपदस्य एका शक्तिः, राजपदस्य अपरा शक्तिः व्यपेक्षा इति उच्यते। तत्र नैयायिकाः व्यपेक्षावादिनः ते तु समासे अतिरिक्ता काचन शक्तिः नास्ति इति वदन्ति। वैयाकरणास्तु समासे खलु भिन्नैव शक्तिः पंकज शब्दवत् इति भूषणसारे श्लोकः। समासे खलु भिन्ना काचन शक्तिः वर्तते। पंकजम् इति पदमस्ति। पंकजम् इति पदस्य काचन शक्तिः वर्तते। पंके जायते इति पंकजम्। परन्तु पंकज शब्देन पद्ममेव कथम् उच्यते? पंके भेकः अपि जायते, अन्यानि पुष्पाण्यपि जायन्ते इति प्रश्ने किं वदन्ति नैयायिकाः? न पंकशब्दस्य पंकः अर्थः
ज इति डप् प्रत्ययः तस्य तु जनिः अर्थः जननम् अर्थः एवञ्च जननकर्ता इत्यर्थः पङ्कजनिकर्ता इति अर्थः तत्र यद्यपि लभ्यते तथापि पङ्कजनिकर्ता पद्मम् इति पुष्पविशेष एवेति कथम् इति पृष्टे किम् उच्यते तत्र पद्मत्वविशिष्टे पद्मे पृथक् शक्तिः स्वीक्रियते इति वदन्ति नैयायिकः नाम पङ्कजपदस्य पद्मत्वविशिष्टे नाम पद्मे पृथक् शक्तिः अस्ति इति नैयायिकाः वदन्ति किल तद्वत् राजपुरुषः इत्यत्र राजस्वामिकपुरुषे राजपुरुष इति समुदायस्य एका अतिरिक्ता शक्तिः भवतु इति वैयाकरणानाम् अभिप्रायः। एवं तु महान् विचारः समासशक्तिविचारः इति तत्र कांश्चन अंशान् अहं प्रतिपादयामि तेन प्रतिपादनेन भवतां तत्र रुचिः भवति चेत् एतत् सम्बन्धिनः ग्रन्थाः भवद्भिः द्रष्टुं शक्यन्ते। पश्यतु राजपुरुषः इत्यत्र नैयायिकमतमे अहं वदामि तेन मध्ये मध्ये वैयाकरणमतमपि उक्तं भवति अस्माकं समयः अपि रक्षितः भवति। चार्थे द्वन्द्वः इति सूत्रं भवति। चार्थे द्वन्द्वः चकारस्य समुच्चय अन्वाचय इतरेतरयोग समाहारः इति चत्वारः अर्थाः भवन्ति इति सिद्धान्तकौमुद्याम् उक्तमस्ति। तत् चार्थे द्वन्द्वः इति तत्र द्वन्द्वः चकारस्य अर्थे भवति इति कथयति भगवान् पाणिनिः। द्वन्द्व समासस्य एतादृश अर्थबोधकत्वम् अस्ति इति कथयितुम् इदं सूत्रं नागतम्। इदं सूत्रं द्वन्द्व संज्ञा विधायक सूत्रम् इति उच्यते वैयाकरणैः। द्वन्द्व संज्ञामपि विदधाति इदं सूत्रं। द्वन्द्व समासस्य अर्थमपि विदधाति इत्युक्तौ एकं सूत्रं कार्यद्वयं न करोति। अतः किं लभ्यते संज्ञा विधायकं सूत्रम्। समासस्य कश्चन अर्थः विशेष रूपेण नास्ति। तर्हि चार्थे द्वन्द्वः इति कथम् उक्तम् इति चेत् तत्र चकारस्य यः अर्थः सः अर्थः तत्र द्योत्यते चेत् द्वन्द्व संज्ञा विधीयते इति अर्थः। तत्र वैयाकरणः पृच्छन्ति चित्रगुः इति बहुव्रीहि उदाहरणम्। चित्रगुः इत्यस्य अर्थः चित्रगोस्वामी इत्यर्थः। चित्रगोस्वामी इति कथं लभ्यते इति चेत् तत्र विचारं कृत्वा नैयायिकेन एवम् उक्तमस्ति। गो इत्यत्र गोशब्दः वर्तते किल। गोशब्दस्य चित्रगोस्वामिनि लक्षणा इत्युक्तम्। तत् चित्रपदं तात्पर्यग्राहकं। तात्पर्यग्राहकं नाम ज्ञायते वा? तस्य अर्थः शाब्दबोधे न भासते,
परन्तु तत्पदम् अस्ति इति कृत्वैव अन्यत् पदम् एतादृश अर्थं बोधयति इत्यर्थः। इदमेव तात्पर्यग्राहकम् इति उच्यते। तत्र पृच्छति वैयाकरणः नैयायिकं प्रति अनेकम् अन्यपदार्थे इति सूत्रम्। अन्यस्मिन् पदार्थे विद्यमानम् अनेकं सुबन्तं समस्यते इति तस्य सूत्रस्य अर्थः। यदि भवान् चित्रगुः इत्यत्र एकमेव पदं लक्षणया चित्रगुः स्वामिनं वदति, चित्रपदं तात्पर्यग्राहकम् इति वदति, तर्हि अनेकम् अन्यपदार्थे इति सूत्रविरोधः इति प्रश्नः। तत्र वदति सत्यम्, आपाततः सूत्रविरोधः एव, परन्तु वस्तुतः सूत्रविरोधः नास्ति। चित्रपदमपि तात्पर्यग्रहद्वारा, चित्रपदं तात्पर्यग्राहकमिति अस्माभिः उच्यते, तात्पर्यग्रहद्वारा चित्रगोस्वामी रूप अन्य पदार्थे विद्यते। अतः अनेकम् अन्य पदार्थे इति सूत्रस्य विरोधः नास्ति। तत्र प्रश्नः क्रियते वैयाकरणैः, एवम् उच्यते चेत् घटः इत्यत्रापि अन्तिमवर्णः घकारोत्तर अकारोत्तर टकारोत्तर अकारोत्तर विसर्गाः तत्र भवन्ति। अन्तिमवर्णः यः विसर्जनीयः स एव वाचकः अस्तु, स एव वाचकः अस्तु। किमर्थं घटशब्दस्य वाचकत्वं स्वीक्रियते? चित्रगुः इत्यत्र गोशब्दस्य वाचकत्वं स्वीक्रियते चेत् प्रकृतेऽपि अन्तिमवर्णस्य वाचकत्वं स्वीकरोतु इति चेत् तथा संकेतः नास्ति। घटशब्दात् कम्बुग्रीवादिमान् बोद्धव्यः इति संकेतः अस्ति। तत्र अन्तिमवर्णः यः विसर्जनीयः वा भवतु अकारः वा भवतु, वस्तुतः अकारः एव अन्तिमवर्णः, विसर्जनीयस्तावत् प्रत्ययस्थाने भवति, सुप्रत्ययस्थाने विसर्जनीयः भवति। अकारः एव घटं बोधयतु इति संकेतः नास्ति किल इति तत्र समाधानम् उक्तम्। एवं समासे तत्र तत्पुरुष समासे राजपुरुषः इत्यत्र राजसंबन्धिनी लक्षणा स्वीक्रियते। राजपदस्य पुरुषपदस्य पुरुषः अर्थः राजसंबन्धिनः अभेदसंबन्धेन पुरुषे अन्वयः इति स्वीक्रियते नैयायिकैः। तत्र वैयाकरणाः पृच्छन्ति राजपुरुषः इति तत्र समासपदप्रयोगः क्रियते। श्रोतुः अर्थज्ञानं भवति। राजपदोत्तरं विभक्तिः लुप्ता सुपो धातु प्रातिपदिकयोः इति सूत्रेण तत्र विभक्तिलोपः जातः इत्यादिकं कति जनाः जानन्ति? अजानन्तोऽपि ते जनाः झटित्येव राजसम्बन्धि पुरुषः इति शाब्दबोधवन्तः भवन्ति। एवञ्च
राजपुरुष इति समुदायस्यैव काचन शक्तिः स्वीकर्तव्या इति ते पृच्छन्ति। व्याकरण तत्र नैयायिकाः वदन्ति भोः राजपुरुषः इति प्रयुज्यते। कश्चन पुरुषः राजपदस्य अर्थं न जानाति, पुरुषपदस्य अर्थं न जानाति, तस्य पुरुषस्य राजपुरुष इति समासात् शब्दबोधः भवति वा? न भवत्येव, न भवत्येव। तेन किं ज्ञायते? तत्र समासे अवयवभूतानि यानि पदानि तेषां पदानाम् अर्थज्ञानम् अपेक्षितम् इति। अर्थज्ञानम् अपेक्षितं चेत् तत्र प्रत्येकपदस्य शक्तिः यथा राज्ञः पुरुषः इत्यत्र भवति तद्वत् राजपुरुषः इत्यत्रापि भवत्येव इति वदति नैयायिकः। पश्यन्तु, कश्चन पुरुषः कृष्णसर्पः इति पदस्य श्रवणं करोति। कृष्णश्चासौ सर्पश्च इति अर्थः तेन गृहीतः। तदानीं चिन्ता नास्ति। कृष्णसर्प इति शब्देन जातिविशेषः वक्तव्यश्चेत् नाम विलक्षण जाति विशिष्टः सर्पः उच्यते कृष्णसर्प शब्देन। तदानीं कृष्णपदस्य अर्थः सर्पपदस्य अर्थः न ज्ञातव्यः। एवमादि शब्दाः बहवः तत्र संस्कृतभाषायां वर्तन्ते। अनन्तरं तत्र वैयाकरणैः एवं पृच्छ्यते। राजपुरुषः इत्यत्र राजसंबन्धिनी राजपदस्य लक्षणा क्रियते। भवता क्रियते तर्हि घनश्यामः इत्यत्र पञ्चगवधनः इत्यत्र च क्लेशः भवति। पश्यतु, पञ्चगवधनः इति प्रयोगः। पञ्च गावः अस्य धनं भवति। पञ्चगव इत्यत्र कर्मधारय समासः। कर्मधारय समासः कदा भवति? कर्मधारय समासे सति सामानाधिकरण्यं भवति। सामानाधिकरण्यं नाम एकार्थवाचकम्। एकार्थवाचकत्वं। पंचपदस्य गोपदस्य च एकार्थवाचकत्वं। नीलो घटः, नीलम् उत्पलम् इत्यादो यथा भवति तद्वत् एकार्थ बोधकत्वं वक्तव्यम्। परन्तु पञ्चगवधनः इत्यत्र बहुरी समासः। पञ्च च ते गावश्च, पञ्च गावः, ते धनं यस्य सः। पञ्चगवधनः इति उच्यते। बहुरी समासस्थले नैयायिकैः व्यपेक्षावादिभिः धनशब्दस्य अन्तिमशब्दस्य पञ्चगवधन स्वामिनी लक्षणा स्वीकृता। पञ्चगवधन स्वामिनी
लक्षणा स्वीकृता। इदम् अयुक्तं स्यात्। कुतः? पंचपदं गोपदञ्च, पंचपदं गोपदञ्च तत्र अर्थबोधकमेव नास्ति भवतां मते, तात्पर्यग्राहकम् इति उच्यते। धनपदमेव पंच गव धन स्वामिनी लक्षकम् इति भवता स्वीक्रियते। तर्हि पंचपदस्य गोपदस्य च सामानाधिकरण्यं कथं भवति? सामानाधिकरण्यं नाम एकार्थबोधकत्वम्। एकार्थबोधकत्वं बोधकत्वमेव नास्ति, एकार्थबोधकत्वं कथं भवति इति प्रश्नः। तत्र समाधानम् उच्यते सामानाधिकरण्यं नाम किम्? तत्पद सामानाधिकरण्यम् अन्यस्मिन् पदे इति बहुत्र व्यवहारः वर्तते। सामानाधिकरण्यम् इति शब्दस्य व्यवहारः तत्र नामन्त्रिते समानाधिकरणे इत्यत्र भवति। लटः शतृशानचौ अप्रथमा समानाधिकरणे इत्यत्र समानाधिकरण शब्दः वर्तते। भिन्न प्रवृत्तिनिमित्तानां शब्दानाम् एकस्मिन् अर्थे वृत्ति सामानाधिकरण्यम् इति कैयटवाक्यं, तत्र सामानाधिकरण्यम् इति शब्दः वर्तते। बहुत्र प्राचीनग्रन्थेषु सामानाधिकरण्यम् इति शब्दः वर्तते। न्यायग्रन्थेषु बहुवारं सामानाधिकरण्यम् इति शब्दः प्रयुज्यते, अन्यस्मिन् अर्थे प्रयुज्यते। भवतु एकाधिकरणवृत्तित्वम् इति अर्थे प्रयुज्यते। परन्तु पदे सामानाधिकरण्यम् इति प्रयोगः किं निबन्धः इति चेत् पश्यामः। तत्पदार्थान्वित स्वार्थबोधकत्वं स्वस्य तत्पद सामानाधिकरण्यम्। परन्तु अभेद संबंधेन नीलो घटः, नील पदार्थ अभेद संबंधेन नील पदार्थेन अन्वितः यः स्वार्थः घटपदस्य अर्थः तद्बोधकत्वं घटपदस्य अस्ति। अतः घटपदं नीलपद समानाधिकरणम्, नीलपद समानाधिकरणम् इति उच्यते। अत्र पदार्थत्वं नाम पदेन भासमानत्वं, पदप्रयोज्य विषयताश्रयत्वम् इति परिष्काररीत्या वदामः। पदेन भासमानत्वं, पदेन तत्र शक्त्या भासमानत्वम्, आकांक्षा द्वारा भासमानत्वं, तात्पर्यग्रहद्वारा भासमानत्वम्, एतत् तृतीयमपि अत्र विवक्षितम्। नीलो घटः इत्यत्र नीलपदेन शक्त्या भासमानं नीलं, नीलं वस्तु। घटपदेन घटः शक्त्या भासमानः। पंचगवधनः इत्यत्र धनपदस्य यदि लक्षणा उच्यते, पंचगवधन स्वामिनी लक्षणा उच्यते, तर्हि पंचगव इति पदयोः अर्थेव नास्ति किल इति चेत् अर्थः मास्तु। पंचपदं गोपदञ्च तात्पर्यग्राहकम् इति उक्तं किल। कुत्र? अस्मिन् शब्दबोधे पंच इति अंशः, गो इति अंशः। पंचपदस्य सत्वात् गोपदस्य सत्वादेव, पंचपदस्य सत्वात् गोपदस्य सत्वादेव भवति। पंचपदस्य सत्वात् गोपदस्य च सत्वादेव भवति। अतः तात्पर्यग्रहद्वारा तस्य तस्य अर्थस्य भानं प्रति तत् तत् पदं प्रयोजकं वर्तते इति कृत्वा तयोः पदयोः सामानाधिकरण्यं भवति। पंचाभिन्नाः गावः, तादृश
गोरूपं धनं तत्स्वामी इत्यर्थः किल। तत्र पञ्चाभिन्नाः गावः इति अंशः शाब्दबोधे भासते। तत्प्रति पञ्चपदं गोपदं च कारणम्, अतः सामानाधिकरण्यं भवितुम् अर्हति इति। अत्र घनश्यामः इति एकं पदं स्वीक्रियते। भवन्तः जानन्ति घनश्यामः नाम घन इव श्यामः, घनश्यामः। तत्र व्यपेक्षावादि मते सूत्र विरोधः भवति। उपमानानि सामान्यवचनैः इति सूत्रम्। उपमानानि सामान्यवचनैः इति सूत्रं, समाससूत्रम्। घनशब्दः उपमानवाचकः, सामान्यवाचकशब्दः श्यामशब्दः। श्यामरूपं तु समानं। घने घने यत् श्यामरूपं वर्तते तत् श्यामरूपं, घने यत् श्यामरूपं वर्तते तत् श्यामरूपं अस्मिन् पुरुषेऽपि वर्तते, भगवति कृष्णेऽपि वर्तते। घनश्याम इति उत्तरभारते वदन्ति खलु। अस्तु, तत्र का अनुपत्तिः व्यपेक्षावादे इति चेत् भवतां मते घनशब्दस्य कोऽर्थः? घनवृत्ति असाधारणधर्मः अर्थः। घनः नाम ज्ञायते सर्वैरपि, घनः नाम मेघः। घनवृत्तिः यः असाधारणधर्मः तत्र लक्षणं, तस्य धर्मस्य श्यामः इत्यत्र यः एकदेशः वर्तते, श्यामपदार्थ एकदेशे, श्यामपदार्थ एकदेशे अन्वयः। श्यामो नाम श्यामरूपवान्। घनवृत्ति असाधारणधर्म अभिन्नं यत् श्यामरूपं तद्वान् इति अत्र शाब्दबोधः स्वीक्रियते। घनवृत्ति असाधारणधर्मः तादृश धर्म अभिन्न श्यामरूपं यदस्ति तदाश्रयः अर्थः इति। इति भवति। तर्हि घनशब्दः घनवृत्ति असाधारणधर्मपरः, असाधारणधर्मपरः घनशब्दः, न तु घनशब्दः उपमानवाचकः। उपमानानि सामान्यवचनैः इति सूत्रम्। अस्माकं मते दोषः नास्ति। वैयाकरणानां मते घनश्याम इति समासस्यैव एकः अर्थः अस्माकं मते भविष्यति इति प्रश्नः। घनश्याम इति समासस्यैव एकः अर्थः भविष्यति। अन्यत्र कुत्रचित् घन इव श्यामः इति वाक्यस्थले घनशब्दः उपमानवाचकः। प्रकृते घनशब्दस्य पृथक् अर्थ एव नास्ति इति चेत् तत्र वदति चिन्ता नास्ति। घनशब्दः घनरूपं यत् उपमानं तद्वृत्ति असाधारणधर्मं ब्रवीति। घनशब्दः घनवृत्तिः यः असाधारणधर्म तं ब्रवीति। ब्रवीतु, परन्तु विशेषणतया घनं ब्रवीति किल। यथा सुप आत्मनः केच् इति सूत्रम्। सुपः आत्मनः केच् इति सूत्रम्। पुत्रं
आत्मनः इच्छति पुत्रीयति इति प्रयोग पुत्रीयति इति तत्र पुत्रीयति इति प्रयोगस्थले तत्र सुप आत्मनः क्यच् इत्यस्ति किल तत्र पुत्रशब्दः पुत्रमात्रपरः वा तर्हि पुत्रशब्दस्य अथवा पुत्रशब्दस्य लक्षणा अस्ति वा इति विचारं विधाय पुत्रशब्दस्य लक्षणा उक्ता तथापि तत्र सूत्रस्य अर्थवर्णनं व्युत्पत्तिवादे कृतं वर्तते तद् विस्तरभयात् मया नोच्यते इदानीम् एवञ्च एकदेशस्य बोधनेऽपि सूत्रस्य समर्थनं कर्तुं शक्यते अन्यः कश्चन प्रश्नः क्रियते अत्र चित्रगुः इत्यत्र चित्रगोस्वामी इत्यर्थः भविष्यति नैयायिकमते गोपदस्य चित्रगोस्वामिनी लक्षणा उच्यते परन्तु वाक्यं भवतु विग्रहवाक्यं चित्राः गावः यस्य इति विग्रहवाक्यं भवति तत्र तु कीदृशः शब्दबोधः भवति तत्र यस्य गावः चित्राः इति बोधः भवति विग्रहवाक्यात् समासवाक्याच्च जायमानयोः शब्दबोधयोः ये विषयाः तत्र विशेष्यभाव वैपरीत्यं दृश्यते इदं किमर्थम् उच्यते इति चेत् राजपुरुषः इत्यत्र नैयायिकमते राजसम्बन्धी अभिन्नः पुरुषः इति बोधः राज्ञः पुरुषः इत्यत्र राजनिरूपितं यत् स्वत्वं तदाश्रयः पुरुषः इति बोधः तर्हि विशेषणविशेष्यभावे वैपरीत्यं वर्तते समासे तावत् अभेदः भासते व्यासे तावत् अभेदः न भासते किल इति चेत् तदर्थम् एव नैयायिकाः वदन्ति बहुव्रीहि समासे एवमेव किल स्वीकर्तव्यम् इति परन्तु वैयाकरणानां मतेपि सर्वत्र विग्रहवाक्यस्य वृत्तेश्च समान आकारक बोधजनकत्वम् इति नियमः नास्ति समासः काचन वृत्तिः तद्धित वृत्तिः अपरा कृद्वृत्तिः एवं भवति किल तत्र समासस्थले भवता पृच्छते समासे येन आकारेण शब्दबोधः भवति राजपुरुषः इत्यत्र राज्ञः पुरुषः इत्यत्र तादृश आकारेण बोधः न भवति इति नैयायिकमते दोषः इति उच्यते तत्र नैयायिकाः वदन्ति पश्यन्तु भोः वैयाकरणः इति शब्दः वर्तते तदधीते तद्वेद इति सूत्रम् व्याकरणम् अधीते वेदव वैयाकरणः तत्र पश्यन्तु व्याकरणम् अधीते यः वैयाकरणः वैयाकरणः इति तु वृत्तिः
वृत्तिः तत्र वैयाकरण इति विव्रियमाणं पदं विवरणं तावत् व्याकरणम् अधीते इति उभयोः एकार्थबोधकत्वं नास्ति वैयाकरणः इत्यस्मात् व्याकरणाध्ययनकर्ता व्याकरणवेत्ता इति अर्थः लभ्यते व्याकरणम् अधीते इति वाक्यात् एककर्तृक व्याकरणकर्मक अध्ययनम् इति बोधः लभ्यते एककर्तृक व्याकरणकर्मक अध्ययनम् इति बोधः भवति अतः विवरणवाक्यस्य विव्रियमाणस्य तत्र वृत्तिविशेषस्य वा वाक्यस्य वा समासस्य वा एक विशेषण विशेष्य भावः इति न नियमः हरिणा भगवता इदम् उक्तम् आख्यातं तद्धितकृतोः यत्र अर्थस्य उपदर्शकं गुणप्रधान भावस्य तत्र दृष्टः विपर्ययः इति पश्यन्तु भवतां सर्वेषाम् अस्माकमपि भवति कृष्णसर्पः इत्यस्ति कृष्णः सर्पः इत्यत्र यो बोधः भवति स एव बोधः कृष्णसर्पपदात् भवति वा गीष्पतिः गीष्पतिः नाम बृहस्पतिः परन्तु गिरां पतिः इति व्यासः यदि क्रियते तत्र अर्थः अन्यः गीष्पतिः इत्युक्तौ बृहस्पतिरेव उच्यते अन्ये वक्तुं न शक्यन्ते धनाधिपः धनस्य अधिपः इति प्रयोगः क्रियते चेत् यः कोऽपि धनाधिपः अस्माभिः वक्तुं शक्यते धनाधिपः इति प्रयोगः क्रियते चेत् कुबेरः एव वक्तुं शक्यते अतः विग्रहवाक्यस्य समासवाक्यस्य च एकरूपेण अर्थबोधकत्वम् इति नायं नियमः इति अत्र वैयाकरणाः पृच्छन्ति उपकुंभम् इति वर्तते नैयायिकमते कुंभपदस्य कुंभसमीपे लक्षणः उच्यते उपशब्दः द्योतकः इति तु सामान्यतः सर्वे वदन्ति द्योत्यार्थः विशेषणमेव भवति सर्वत्र द्योत्यार्थः विशेष्यः न भवति उपकुंभम् इत्यत्र समीपम् इति द्योत्यार्थः कथं विशेष्यं भवितुम् अर्हति इति वैयाकरणैः पृच्छ्यते तथा कोऽपि नियमः नास्ति इति नैयायिकः प्रतिष्ठते इति वर्ततेष्ठा गति निवृत्तौ इति धातुष्ठा धातोः गति निवृत्तिरर्थः प्र इति उपसर्गे सति आत्मनेपदमपि भवति तत्र अन्यः एव अर्थः भवति प्रशब्देन द्योत्यमानः अर्थः गत्यारम्भः इति गत्यारम्भः इति अर्थः सः अर्थः गत्यारम्भः इति अर्थः सः अर्थः विशेष्यतया भाति प्रतिष्ठते इत्यस्य अर्थः गत्यभावे सति या गतिः अथवा गत्यभावे सति यः गतेः उपक्रमः स एव प्रस्थानं भवति एवञ्च तत्र उपकुंभम् इत्यत्र कुंभसमीपम् इति अर्थबोधे कोऽपि दोषः
नास्ति इति तत्र उच्यते। तत्र बहवः विचाराः भवन्ति। अन्यः कश्चन मुख्यः विषयः उच्यते, अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रम् अस्मिन् विषये बहु वक्तव्यम् अस्ति। मया बहु संक्षेपेण उच्यते, तथापि यद् उच्यते तत्र किञ्चित् विवरणपूर्वकमेव उच्यते। अर्थवत् अधातुः अप्रत्ययः प्रातिपदिकम् इति सूत्रम्। धातुं प्रत्ययं प्रत्ययान्तं च वर्जयित्वा अर्थवत् शब्दस्वरूपं प्रातिपदिकसंज्ञं स्यात् इत्येव अस्ति सिद्धान्तकौमुद्यां। तत्र अर्थवत्वं प्रातिपदिकसंज्ञायां निबन्धनं भवति, प्रयोजकं भवति। समासस्य प्रातिपदिकसंज्ञा अपेक्षिता वा न वा? समासस्य प्रातिपदिकसंज्ञा नास्ति चेत् तदनन्तरं सुप् न भवति। राजपुरुषः, राजपुरुषौ, राजपुरुषाः इति सुप् न भवति तदुत्तरम्। यतः ज्ञा प्रातिपदिकात् इति सूत्रमस्ति। प्रातिपदिकात् उपरि एव सोजसमुच्चस्ताभ्यां बिस् इति सूत्रेण सुप् प्रत्ययाः विहिताः सन्ति। इदानीं पश्यतु, अर्थवत् अधातुः अप्रत्ययः इत्यत्र अर्थवत्वं प्रातिपदिकसंज्ञायां प्रयोजकम् इति उक्तम्। यदि राजपुरुषः इत्यस्य कश्चन विशिष्टः अर्थः नास्ति तर्हि कथं प्रातिपदिकसंज्ञा स्यात् इति चेत् तर्हि किमर्थं किं कर्तव्यं? काचन शक्तिः स्वीक्रियताम्। अर्थवत्वं नाम अर्थबोधकत्वम्, अर्थवाचकत्वं स्वीक्रियताम् इति चेत् ओहो, राजपुरुषः, नृपपुरुषः, राजभृत्यः, बहूनि पदानि सन्ति। पदानां योजनेन बहवः समासाः भवन्ति। अनन्त समासानां शक्तिकल्पनापेक्षया राजपदस्य एका शक्तिः, पुरुषपदस्य अपरा शक्तिः इति स्वीक्रियते चेत् सर्वत्र समासे अन्वयबोधः भवितुमर्हति इति। तत्र प्रश्नः, अर्थवत्वं सूत्रे उक्तं प्रातिपदिकसंज्ञायाः हेतुत्वेन। अर्थवत्वं कथम् इति चेत् राजपुरुषः इत्यत्र समासस्य अर्थवत्वं नास्ति चेदपि समासघटकस्य अर्थवत्वम् अस्ति चेदपि अलम् इति एकं समाधानम्। अथवा अर्थवत्वं समासे मास्तु, भवदभीतम् अर्थवत्वं मास्तु, अतएव सूत्रकारः कृत् तद्धित समासाश्च इति अनन्तरसूत्रं कृतवान्। कृदन्तं तद्धितान्तं समासश्च अनेन सूत्रेण प्रातिपदिकसंज्ञां लभन्ते इति। अनेन सूत्रेण किं ज्ञायते? अर्थवत् शब्देनैव समासस्य प्रातिपदिकसंज्ञायां लब्धायां कृत्तद्धित समासाश्च इति सूत्रं किं करोति? समासस्य प्रातिपदिकसंज्ञां यतः विदधाति अतः तत्र अर्थवत्वं नास्ति इत्यर्थः। समासे शक्तिः नास्ति इत्यर्थः इति। परन्तु कौमुद्यां किम् उक्तं? वाक्यस्य प्रातिपदिकसंज्ञा निवृत्त्यर्थम् इदं सूत्रम् इत्युक्तम्। तत्र वृत्तिः एव वर्तते, यत्र संघाते पूर्वो भागः इति किञ्चित् काचन वृत्तिः वर्तते।
तत्र वाक् तेन वाक्यस्य न इति कौमुद्यां वर्तते। वाक्यस्य व्यवच्छेदः भवति। वाक्यस्य व्यवच्छेदार्थमेव इदं भवति कृत्तद्धित समासाश्च इति सूत्रं नियामकम् इति तैः उक्तम्। तत्र एते वदन्ति किमर्थं नियामकत्वं वक्तव्यं, तत्र वाक्यस्य निवृत्तिः न कर्तव्या, वाक्यार्थस्तु आकांक्षया लभ्यते। वाक्ये शक्तिः नास्त्येव, वाक्यस्य अर्थवत्वम् अतः नास्त्येव, अतः अर्थवत् सूत्रेणैव तत्र वाक्ये प्रातिपदिक संज्ञा निरस्ता, अनेन सूत्रेण किमर्थं निरसनीयम् इति नैयायिकानाम् आशयः। अनन्तरं एतद्विषये महान् विचारः वर्तते। तत्र वैयाकरणैः अत्र महान् पराक्रमः कृतः अर्थवत् सूत्र कृत्तद्धित समासश्च इति सूत्रद्वय विषये महान् पराक्रमः कृतः। एतत् सूत्रद्वयेनैव तत्र समासे पृथक् शक्तिः, समासे पृथक् शक्तिः अस्ति इति ते निरूपयन्ति, एतत् सूत्रबलेनैव निरूपयन्ति इति स्थितिः। तद्विषये वयम् इदानीं विचारं न कुर्मः। इतः परम् अन्यं विषयं पश्यामः। तत्र समुदाय शक्तिः एकार्थी भावः। व्यपेक्षा नाम तत्र पृथक् शक्ति अवयव शक्तिः इति एतावत् पर्यन्तम् उक्तम्। एकार्थी भावः यदि स्वीक्रियते तर्हि निषादस्थपत्यधिकरण न्याय विरोधः। एकार्थी भावः यदि स्वीक्रियते तर्हि निषादस्थपत्यधिकरण न्याय विरोधः। कथम् इति चेत् Please stand by. क्षन्तव्य मध्ये कश्चन क्लेशः जातः। तत्र एकार्थी भावः स्वीक्रियते चेत् निषादस्थपत्यधिकरण न्याय विरोधः भवति इत्युच्यते। कथम्? एतया निषादस्थपतिं याजयेत् इति मीमांसा तत्र वेदवाक्यं वर्तते। निषादश्चासो स्थपतिश्च इति कर्मधारय समासो वा, निषादानां स्थपतिः इति तत्पुरुष समासो वा इति विचार्य तत्र कर्मधारय समासः एव कर्तव्यः इति निर्णयः कृतः। अत्र प्रश्नः, यदि समासे शक्तिः अधिका वर्तते तर्हि कर्मधारय समासो वा भवतु, तत्पुरुष समासो वा भवतु, कः विशेषः? तत्पुरुष समासः यदि स्वीक्रियते तर्हि निषादानां स्थपतिः इत्युक्तौ निषादपदस्य निषाद संबंधिनी लक्षणा वक्तव्या।
निषाद संबंधिनी लक्षणा वक्तव्या। यदि कर्मधारय समासः स्वीक्रियते तदानीं लक्षणा न भविष्यति इति वदन्ति। यदि समासे पृथक् काचन शक्तिः स्यात् तर्हि लक्षणायाः प्रसक्तिरेव नास्ति। तत्पुरुष समासो वा भवतु, कर्मधारय समासो वा भवतु, निषादस्थपतिः इत्यस्य अयमर्थः इत्येव भविष्यति। तर्हि तस्य अधिकरणस्य, मीमांसाशास्त्रसिद्धस्य अधिकरणस्य तत्र अपेक्षैव न स्यात् इति कश्चन दोषः अत्र नैयायिकैः उच्यते। पर्यवस्यच्छाब्दबोधा विदूर प्राक्षणस्थिते शक्तिग्रहेऽन्तरङ्गत्व बहिरङ्गत्व चिन्तनम् इति काचन कारिका वर्तते। पर्यवस्यच्छाब्दबोध अविदूर प्राक्षणस्थिते शक्तिग्रहे अंतरंगत्व बहिरंगत्व चिंतनम् इति अयं श्लोकः। अतएव आन्महतः समानाधिकरण जातीययोः इति सूत्रस्यापि संगतिः भवति। आन्महतः समानाधिकरण जातीययोः इति सूत्रम् अस्ति। तत्र महत्पदं स्वीकृतं। महत्पद महा बाहुः इत्यत्र आ भवति, आत्वम् आत्वं भवति। यदि समास घटकं पदम् अनर्थकम् इति उच्यते, समास घटकं पदं यदि अनर्थकं तदा अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषया अर्थवानेव महत् शब्दः, अर्थवानेव महत् शब्दः गृहीतो भवति। तर्हि समासे यत् महत्पदम् अस्ति तस्य आत्वं तु न स्यात्, तस्य आत्वत्वं तु न स्यात्। अनन्तरं वैयाकरणाः पृच्छन्ति वषट्कर्तुः प्रथमभक्षः इति मीमांसायां चिन्तितं वाक्यं। वषट्कर्ता यः वर्तते होता तस्य प्रथमभक्षणं भवति। तत्र भक्षणम् उद्दिश्य प्रथमत्वं न विधीयते इति अत्र एकप्रसरताभङ्गः इति कश्चन न्यायः उच्यते। एतत् सर्वं तु अत्र विवरणीयं भवति। तत्र वैयाकरणानां प्रश्नः भक्षणम् उद्दिश्य प्रथमत्वं न विधीयते इति उच्यते मीमांसकैः। कुतः उच्यते? प्रथमपदस्य पृथक् अर्थः नास्ति, भक्षणपदस्य पृथक् अर्थः नास्ति, भक्षपदस्य पृथक् अर्थः नास्ति इति कृत्वैव वैयाकरणाः तथा वदन्ति, इति कृत्वैव वैयाकरणाः तथा वदन्ति इति ते पृच्छन्ति। अत्र इतरे नैयायिकाः वदन्ति तथा नास्ति, तथा नास्ति। तत्र तत्र प्रथम भक्ष इति पदस्य पृथक् अर्थः नास्ति इति अर्थो नास्ति, परन्तु समासे एकं पदार्थम् उद्दिश्य अपरस्य पदार्थस्य विधानं न भवितुमर्हति। अत्र आकांक्षा नास्ति, आकांक्षा न कल्प्यते। अतः तत्र प्रथम भक्षा इत्यत्र भक्षणम् उद्दिश्य प्रथमत्वं न विधीयते इत्युक्तमस्ति।
तत्र विभाषा इति सूत्रमस्ति। तत्र इदं भवन्तः सर्वे जानन्ति एव, समासः सर्वदा कर्तव्यः इति नास्ति किल नियमः। नीलो घटः इति वक्तुं शक्यते, नीलघटः इत्यपि वक्तुं शक्यते। सर्वदा समासः वक्तव्यः इति नियमः नास्ति। विभाषा इति सूत्रं, तत् सूत्रम् अनुवादकं वैयाकरणैः उक्तम्। एवं सविशेषणानां वृत्तिर्न वृत्तस्य विशेषणयोगो न इति वार्तिकम् अस्ति। तत्र रुद्धस्य राजमातङ्गाः इत्यस्ति। राजमातङ्ग इति समासस्य कश्चन अर्थः अस्ति चेत् रुद्धस्य इत्यस्य राजनि अन्वयः न भवति। सविशेषणानां वृत्तिर्न रुद्ध इत्यनेन अन्वयः राज्ञः यदि भवति तर्हि राजमातङ्गाः इति न भवति। यदि राजमातङ्गाः इति भवति तदनन्तरं राजनि रुद्धस्य इति अन्वयः न भवति इति अस्य अर्थः। सविशेषणानां वृत्तिर्न वृत्तस्य विशेषणयोगो न इति। तत्र वैयाकरणानां प्रश्नः, एकार्थी भावः यदि न स्वीक्रियते, एकार्थी भावः यदि न स्वीक्रियते इदं वार्तिकं विधायकं स्यात्। अस्माकं मते अस्य वाक्यस्य वार्तिकस्य आवश्यकता एव नास्ति। यतः राजमातङ्ग इति विशिष्टः कश्चन अर्थः। तत्र तस्य रुद्धस्य इत्यस्य अन्वयः न भवत्येव, तर्हि इदं वार्तिकम् अनावश्यकम् इति तैरुक्तम्। नैयायिकाः अपि वदन्ति सापेक्षम् असमर्थवत् भवति इति भाष्यमस्ति। भाष्य वचनेन सिद्धमेव वार्तिकमपि अनुवदति। यद्यपि वार्तिकं पूर्वम् अनन्तरं भाष्यं, तथापि उभयमपि एक तत्र समर्थपदविधिः इति सूत्रानुसारेणैव भवति। सापेक्षम् असमर्थं भवति इति समर्थसूत्रेणैव ज्ञातम् इति कृत्वा इदम् अनुवादकम् इति वयमपि वदामः इति। तत्र वैयाकरणाः अस्मिन् विषये मया अनन्तरं विस्तरेण वक्तव्यं भवति, अतः सामान्यतः वदामि। विभाषा इति सूत्रं वैयाकरणमते न विधायकं, नूतनं किमपि न करोति। तत्तु अनुवादकं। लोके तावत् यथेच्छं वाक्यं समासं वा जनाः प्रयुञ्जते, अनुवादकम् इति वैयाकरणपक्षः। नैयायिकानां पक्षे तु विभाषा इति सूत्रं विधायकं भवति इति एकः दोषः। सविशेषणानां वृत्तिर्न वृत्तस्य विशेषयोगो न इति वार्तिकम्। तत् वार्तिकम् अनुवादकम् इति वैयाकरणपक्षः। नैयायिकपक्षे तत् विधायकं भविष्यति। विधायकत्वे को दोषः? किञ्चित् कार्यगौरवं भविष्यति, किञ्चित् अप्राप्तं प्रापणीयं भवति इति गौरवम् इति प्रश्नः। नैयायिकास्तु अङ्गीकुर्वन्ति, भवतु तेन किम्। समासे पृथक् शक्ति कल्पनापेक्षया एतादृशं किञ्चित् गौरवम् अस्माकम् इष्टमेव इति वदन्ति। एतद्विषये समासविषये शक्तिः अस्ति वा न वा इति विषये बहु वर्तते। मया तु सामान्यतः कानिचन स्थलानि उक्तानि, तत्रापि अन्तः विचारः न कृतः, परन्तु वस्तुतः इतोपि स्पष्टतया मया वक्तव्यं, तावान् समयः अत्र नास्ति इति कृत्वा मया अत्र उपरमः क्रियते समासशक्तिविषये। श्वः तावत् अस्माकम् अन्तिमं विवरणं भविष्यति। शाब्दबोधः कथं भवति, कीदृशाकारः भवति इति श्वः पश्यामः। नमस्कारः आचार्य मधुसूदन अडिगः। नमस्कारः।
समासविषये मीमांसकाः किं कथयन्ति सत्यं वा? मीमांसकाः नैयायिकाश्च एकरूपाः भूषणसारे मीमांसकपक्षः नैयायिकपक्षवत् अनुद्य खण्डितः अस्तु धन्यवादः एकार्थी भावं न स्वीकरोति न स्वीकरोतु अस्तु अयं विषयः पशुना यजेत इति वाक्यार्थविवरणकाले खण्डदेवाचार्यैरपि चतुर्थाध्याये उक्तः अन्ये पृच्छन्ति वा? अन्ये न पृच्छन्ति तर्हि श्वः पश्यामः समयः जातः इति भाति सर्वे गन्तुकामाः सन्ति तर्हि श्वः पश्यामः अस्तु प्रणामः।